सर्वेभ्यो नमो नमः। मम नाम लक्ष्मी। अहम् अरुणसमूहस्य शिक्षिका। अस्माकं समूहस्य कनिष्ठतमान् छात्रान् प्रोत्साहयन्ति। ते एकेन प्रार्थनायाः गीतद्वयेन च कार्यक्रमस्य आरम्भं करिष्यन्ति। नमो नमः. Welcome everyone. I am the teacher of the youngest of the group, the Aruna. Please encourage our youngest children as they are just learning to learn the difficult language that they are always used to English, and they do find it difficult to understand the pronunciation and the matras in the aksharams. Please encourage them, and they will be starting the program with a prayer and 2 geetam today. Dhanyawadaha. There is a lot. The students will introduce themselves. The first one, Abhigya. There's a lot of feedback. Mama nama Abhigyanaha. Eko brikshaha eka shaka eka madhuraphalam. Ekashchandraha eka tara ekam gaganataram. Now we're going to make a little stage jump. Ekam debragriham. Eko desha eka vakti ekam rashtrahitam. Ekam rashtrahitam. Ekam rashtrahitam. Dhanyawadaha. Very nice. Oh, Samichinam. Aryaveer. Mama nama Aryaveeraha. Eko brikshaha eka shaka ekam madhuraphalam. Ekashchandraha eka tara ekam gaganatalam. Eko deva eka puja eka devagruham. Eka desha eka bhakti ekam rashahitam. Ekam rashahitam. Ekam rashahitam. Namaste. Anvi. Mama nama Anvi. Chatako brute chu chu chu. Bashati kukuro bow bow bow. Vadati bidalo meow meow meow. Bekaha katayati dran dran dran. Vyagro prasarati sar sar sar. Vyagro garjati gur gur gur. Kanta ninadati dan dan dan. Vayam hasamu ha ha ha. Vayam hasamu ha ha ha. Eko vrikshaha eka shaka ekam madhuraphalam. Ekashchandraha eka tara ekam gaganatalam. Eko devaha eka puja ekam devagraham. Eko ekam rashtrahitam. Ekam rashtrahitam. Dhanyawadaha. Chandrasekhar. Namaste. Namaste. Mama nama Chandrasekharaha. Adi puja gananatham vande. Siddhi buddhitam vanim vande. Yadukula tilakam krishnam vande. Shivam hi shubhakara devam vande. Chatako brute chu chu chu. Bashati kukuro bow bow bow. Vadati pitalo meow meow meow. Bekaha katayati drown drown drown.
वायुः प्रसरति सर् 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 व्याघ्रो गृह्यति गुर् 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 घण्टा निनदति डन् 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 वयम् असामो हा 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 वयम् असामो हा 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 एको वृक्षः एका शाखा एकं मधुरफलम् एकश्चन्द्रः एका तारा एकं गगनतरम् एको देवः एका पूजा एकं देवगृहम् एको देशः एका भक्तिः एकं राष्ट्रहितम् एकं राष्ट्रहितम् एकं राष्ट्रहितम् नमस्ते धन्यवादः समीरा नमस्ते मम नाम समीरा आदिपूज्य गणनाथं वन्दे सिद्धिबुद्धिदां वाणीं वन्दे यदुकुलतिलकं कृष्णं वन्दे शिवं हि शुभकरदेवं वन्दे चटको ब्रूते च्यू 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 वसति कुकुरो बौ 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 वदति बिडालो म्याऊ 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 बेकः कथयति ड्रान् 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 वायुः प्रसरति सर् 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 व्याघ्रो गर्जति गुर् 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 घण्टा निनदति ढन् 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 वयं हसामो हा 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 वयं हसामो हा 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 एको वृक्षः एका शाखा एकं मधुरफलम् एकश्चन्द्रः एका तारा एकं गगनतलम् एको देवः एका पूजा एकं देवगृहम् एको देशः एका भक्तिः एकं राष्ट्रहितम् एकं राष्ट्रहितम् एकं राष्ट्रहितम् नमस्ते धन्यवादः सम्यक् सर्वेषां सम्यक् गीता भगिनी नमस्कारः मम नाम गीता अहं बालकेन्द्रमस्य अयनं कक्ष्यां शिक्षणं करोमि I teach Balakendra level 1. We'll get my students to start presenting. We'll start with Arjun. नमस्कारः मम नाम अर्जुन अहं नगरे वसामि अहं संख्यागीतं गायामि एकम् एकम् आगच्छ द्वे द्वे स्वागतं त्रीणि त्रीणि उपविश्य चत्वारि चत्वारि कुशलं किं पञ्च पञ्च कविशः षट् षट् कृपया वद सप्त सप्त दुग्धं पिब अष्ट अष्ट पुनर्मिलामः नव नव नमस्ते दश दश राम राम धन्यवादः We'll now have Guhan. नमस्कारः मम नाम गुहनः अहं ब्रिस्बेन् नगरे वसामि अहं जयगणेशगीतं गायामि जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां करिवदना हेरम्ब विघ्नेश्वर पाहि मां शिवतनया वितरमतिं विघ्नहर रक्ष मां मोदकं समर्पयामि गजवदना पाहि मां कुसुमै सम्पूजयामि गिरिजसुत रक्ष माम् एकदन्त सुमुख गणपते हिमतिं पाहि मां वरद सुगत सुपत देहि विद्यां मे रक्ष मां धन्यवादः We'll have Arnav next.
नमस्ते, मम नाम आर्नवः। अहं ब्रिस्बन् नगरे वसामि। अहं सुभाषितं वदामि। समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। धन्यवादः। Next, we'll have Mihika. मम नाम मिहिका। अहं सिड्नी नगरे वसामि। अहं सुभाषितं वदामि। गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयने स्मरेन् नित्यं दुःस्वप्नं तस्य नश्यति। धन्यवादः। We'll have Neil next. Okay. Mama naam Neelah. Aham Melbourne nagare vasami. Aham Sankhyageetam gayami. Ekam ekam agacha. Dve dve swagatam. Trini trini upavisha. Chavari chavari kushalam kim. Pancha pancha ka visheshaha. Shat shat kripayavata. Sapta sapta tutam pipa. अष्ट अष्ट पुनर्मिलामः नव नव नमस्ते दश दश राम राम। धन्यवादः। Sevita. मम नाम सेविता। अहं सिड्नी नगरे वसामि। अहं भगवद्गीताश्लोकानि पठामि। धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्योपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यामतीं च व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता। धन्यवादः। Vihan. नमस्कारः, मम नाम विहानः। अहं मेल्बर्न् नगरे वसामि। मम गृहे मम माता पिता लघुभगिनी अहं च वसामः। मम शालायाः नाम ओवेन्स् प्रैमरी। अहं पञ्चमकक्षां पठामि। मम वर्गशिक्षकस्य मिस्टर् होलोवे अहं संस्कृतं पठामि। मम मित्रेण सह अहं क्रीडामि। मम माता पच्यति। अहम् ओदनं खादामि। अहं जलं पिबामि। रात्रौ सन्तोषेण निद्रां करोमि। धन्यवादः। Arvind. नमस्कारः, मम नाम अरविन्दः। अहं पर्त् नगरे वसामि। अहं चतुरस्य काकस्य कथा कथयामि। चतुरः काकः। एकः काकः अस्ति। काकस्य पिपासा अस्ति। काकः अत्र पश्यति, जलं नास्ति। तत्र पश्यति, जलं नास्ति। सः सर्वत्र पश्यति, कुत्रापि जलं नास्ति। काकः वनं गच्छति। तत्र सः एकं गतं पश्यति। गते किञ्चित् जलम् अस्ति। काकः चिन्तयति, कथम् अहं जलं पिबामि? काकः एकम् उपायं करोति। काकः शिलाखण्डं स्वीकरोति, हते स्थापयति, जलम् उपरि आगच्छति। काकः पुनः पुनः शिलाखण्डं स्थापयति, जलम् उपरि उपरि आगच्छति। काकः जलं पिबति। काकः सन्तोषेण गच्छति। धन्यवादः। The next is Adarsh, and I'll be playing a recording.
नमस्ते, मम नाम आदर्शः। अहं मेल्बर्न् नगरे वसामि। अहं गीतं गायामि। एषः स्नेहालुगुतातः अङ्गुष्टः निकटे निवसति ननु माता। तज्जनी ज्येष्ठा पुत्री दीर्घतमा मध्यमा तस्याः भगिनी मनोरमा अनामिका कनिष्ठबाला अन्ते च कनिष्ठिका हस्तकुटुम्बं मम पश्य हस्तदयेन प्रणमामि आशीर्वादं विन्दामि। धन्यवादः। Dhanyavadaha, Bahini. One of the students is not well, so he could not join. So that brings us to the end of level 1 students from my class. Okay. Namo Namaha Sarvebhyah. Aham Shanti. Advitiya Sarani Tritiya Prapadya Vargasya Shikshika. So I'll call on, Aham share Karumi. Can you all see the slides? The deck? दृश्यते भगिनी। Drishyate? Dara, you ready? Yep. Okay. And we do have Dara, Skanda, and Sinchana and Trividyartha. Okay, start. सर्वेषां स्वागतं। मम नाम धारा। वयं बालकेन्द्रं द्वितीयस्तरस्य छात्राः। वयं द्वे विषयाः प्रदर्शयामः, भारतं संस्कृतं च। प्रथमं भारतस्य विषये वार्तालापं स्कन्दः, श्रीविद्यार्थः, सिञ्चना मध्ये। हरि ओम श्रीविद्यार्थः, कथम् अस्ति? अहं सम्यक् अस्मि, धन्यवादः। नमो नमः प्रियमित्राणि। कुत्र गतः? यात्रा। अद्य प्रभाते अहम् आगतः। कुत्र? कति दिवसयात्रा? भारतस्य मैसूरुनगरे 20 दिनानि मम माता सह। मैसूरु अति सुन्दरम् अस्ति। सत्यं, भारते सुन्दराणि नगराणि सन्ति। बेङ्गलूरु नगरं मम अतिप्रियम् अस्ति। तत्र मम भ्राता सह अहं बहु मजितवान्। केरल मम प्रियं गुरुवायूर्मन्दिरं गन्धपुष्पधूपदीप सह दिव्यमयम् अस्ति। अहं मैसूरुनगरे विवाहे गतवती। अहो, अहं कदलीपत्रे खादितवती। सुलभं नासीत्, तथापि मजेयम्। अहं भारतीय स्वतन्त्रदिने अपि गतवती। तत् सुन्दरं। हे, क्रीडामः वा? किं क्रीडा? एकं स्थानं चिनुत, तस्य विषये 5 वस्तूनि वदामः। अहं क्रीडितुं शक्नोमि वा? आम्। प्रश्न। गुरुवायूर्मन्दिरे श्रीविद्यार्थः किं पश्यति? एकं गुरुवायूरप्पन् मूर्ति। 2 वर्णमालाः। गजः। 4 तुला। सुन्दरदीपाः। उत्तमं प्रश्नं। स्वतन्त्रदिने सिञ्चना किं पश्यति? ध्वजारोहणं। वीरसैनिकाः। छात्राणां प्रदर्शनम्।
विमानानां प्रदर्शनम्। अश्वः सवारः। अति उत्तमम्। स्कन्दस्य क्रीडा अपि उत्तमम्। वन्दे मातरम्। अग्रे संस्कृतस्य प्रदर्शनम्। नमो नमः सर्वेभ्यः। मम नाम याशिका। संस्कृतकक्षायां वयं छात्राः सुभाषितं, गीतं, लेखनं, पठनं, कथनं, सम्भाषणम् इति संस्कृतशिक्षणं प्राप्नुवन्ति। वर्गे गृहे च वयं संस्कृतस्य अभ्यासं कुर्मः। अतः संस्कृतं कठिना भाषा वा सुलभं वा किञ्चित् प्रयत्नेन सुलभम् एव इति वयं छात्राः प्रदर्शयामः। मम नाम अदिति। मम सुभाषितं शृणोतु। हस्तस्य भूषणं दानं, सत्यं कन्ठस्य भूषणं, कर्णस्य भूषणं शास्त्रं, भूषणैः किं प्रयोजनम्? Charity is the real ornament for one's hands. Speaking the truth is the ornament for one's voice. Listening to the scriptures is the ornament for our ears. Then where is the need to embellish the hand, neck, and ears with ornaments? Dhanyavadaha. मम नाम सोमेशः अहम् एकं सुभाषितं वदामि My name is Somesh. Let me tell you a good saying. अन्नदानं परं दानं विद्यादानं मतः परम् अनेन शनिका तृप्तिः यावत् जीवं च विद्यया. The gift of food is the highest gift, and the gift of knowledge is also the highest gift. We get momentary satisfaction with food until we get hungry again. With knowledge, we get lifelong satisfaction. Dhanyavadaha. मम नाम षण्मुखा। अहं वनम् इति पाठं पठामि। एतत् वनम्, एषः उटजः, सः ऋषिः, सः गुरुः, सः बालकः लवः, एषः कुशः। ऋषिः बालौ रामायणं पाठयति। लवः कुशः च रामनाम जपन्ति। सा सीता जनकसुता, सा अपि रामनाम जपति। सीता शुकं पालयति। शुकः अपि रामनाम वदति। रामायणम् अतीव मधुरम्। रामनामम् अपि मधुरम्। धन्यवादः। नमस्कारः। मम नाम कार्तिकेयः। कृपया कथां शृणोतु। एषः काकः। काकः वृक्षशाखायाम् उपविशति। सः रोटिकां खादति। तदा शृगालः आयाति। शृगालः काकं कथयति, काकराज, एकं गीतं गाय। तव गानम् अतिमधुरम् इति। मूढः काकः गीतं गायति। तदा रोटिका अधः पतति। चतुरशृगालः रोटिका सहिततया धावति। काकः निराशः भवति। धन्यवादः। सात्विका अस्ति वा? सात्विका नास्ति।
We will continue with level 3. Ditya अस्ति वा? नमो नमः। मम नाम दित्या। अहं गीतं गायामि। अहं प्रभाते उत्तिष्ठामि, माता पितरो प्रणमामि। देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि। देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि। विना विलम्बं शालां गच्छन् पाठ्यांशानवगच्छामि। सर्वान् विषयान् सम्यगधीत्य बुद्धिविशदतां प्राप्नोमि। शिष्टाचारान् साधुविचारान् वृद्धिकराणाकलयामि। विद्याभ्यासाचारविचारैः सर्ववन्द्यतां विन्दामि। अहं प्रभाते उत्तिष्ठामि, माता पितरो प्रणमामि। अहं प्रभाते उत्तिष्ठामि, माता पितरो प्रणमामि। धन्यवादः। श्री वदतु। नमो नमः। मम नाम श्री। कृपया कथा शृणोतु। I will now tell you a story. किन्नः काकः, the sad crow. एकः वृक्षः, वृक्षे एकः काकः निवसति। काकस्य वर्णः कृष्णः. There was a tree. On the tree there lived a crow, and the crow was black. एकः सरोवरः, सरोवरे एकः हंसः वसति। हंसस्य वर्णः श्वेतः. There was a river. On the river there lived a swan, and the swan was white. काकः हंसं पश्यति. हंसः सदा स्नानं करोति, अतः हंसः श्वेतः इति काकः चिन्तयति. The crow sees the swan. The crow thinks that the swan is always taking a bath. That's why the swan is white. काकः सरोवरे स्नानं करोति, शरीरं मार्जयति, पुनः पुनः स्नानं करोति. The crow also takes a bath and cleanses himself. He bathes again and again. शरीरं व्रणाः भवन्ति. His whole body becomes sore. अहं श्वेतः न भवामि इति काकः खिन्नः भवति. सः अन्यत्र गच्छति. I will never become white, said the crow sadly, and he goes somewhere else. धन्यवादः. चातकी अस्ति वा? नमो नमः। मम नाम चातकी। अहं सुभाषितानि वदामि। वृथा वृष्टिः समुद्रेषु, वृथा तृप्तस्य भोजनं, वृथा दानं समुद्रेषु, वृथा दीपो दिवापि च. Rain which falls upon the sea is useless. So is food for one who is satisfied. A gift for one who is wealthy is useless, and a burning lamp in the daytime is useless. Narasya-bharanam rupam, rupasya-bharanam gunah, gunasya-bharanam jnanam, jnanasya-bharanam kshama. This means beauty is like an ornament of man, good qualities is an ornament of beauty, knowledge is an ornament of good qualities, and forgiveness is an ornament of knowledge. Dhanyavadaha. धन्यवादः. शशि भगिनी. That's okay. I'm done. न श्रूयते. न श्रूयते भगिनी.
हरि ओम। हरि ओम। इदानीं श्रूयते वा? अस्तु, सर्वेषां सुस्वागतम्। इदानीं सुपदा इति चतुर्थस्तरस्य छात्रैः कार्यक्रमाः अनुवर्तन्ते। प्रथमं तु श्रवणस्य, अहं तत्र गत्वा शेर् करोमि, पुनः अत्र आगच्छामि, क्षम्यताम्। तस्मिन् कंप्यूटर मध्ये किमपि अभवत्। श्रावणः, श्रावण, do you have your Yeah, I'll have to open it up. Just 1 second. क्षम्यतां, किमपि अभवत् तस्मिन् कंप्यूटर मध्ये। Traffic is for some reason, I don't know. नमो नमः। कृपया सर्वे म्यूट करोतु। You can try sharing again. हाँ, दृश्यते वा? इदानीं दृश्यते खलु? दृश्यते भगिनी। Can you see the PowerPoint? I have to go. Shravan is morning. Best way to get to hers. Manjunath Mohoday, can you please mute yourself? No good ways. Manjunath Mohoday, can you please mute yourself? ICV is best. ICV, but getting to ICV, getting the filter. I have messaged them also, Bhagini. I think the host can mute everybody actually. yeah. Soumya Bhagini, कृपया करो। Normal work, 9 o'clock. 9 o'clock is easy. Because opposite traffic. The city, from there it is free. He must be on his phone here. From city I can see. Then it is a bit quiet. How stupid can you? श्रावण वदतु। सर्वेभ्यः नमो नमः। Can you see the screen? Sorry, can you see the screen? आम्। Okay. पश्यामः। मम नाम श्रवणः। अहं वर्षत्रयैः संस्कृतभारत्याः बालकेन्द्रे अध्ययन् अस्मि। अस्मिन् वर्षे चतुर्थस्तरस्य विद्यार्थिः अस्मि। अस्मिन् संस्कृतदिनस्य सन्दर्भे भगवद्गीतायाः विषये किञ्चित् वक्तुम् इच्छामि। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भगवद्गीता महाभारतस्य भीष्मपर्वे अस्ति।
गीता सर्वेषां वेदानां सारः अस्ति। कुरुक्षेत्रस्य युद्धभूमौ पाण्डुकुमारः अर्जुनः सन्देहपूर्णः आसीत्। तदा पाण्डुकुमारः अर्जुनस्य भवान् कृष्णस्य च मध्ये प्रमुखसम्भाषणं भवति। अत्र कृष्णः तस्मै मानवस्य जीवने कर्तव्यस्य धर्मस्य च महत्त्वं विस्तारेण वदति। पार्थ, भवान् राजकुमारः, त्वं भवतः राजधर्मानुसारं कार्यं कुरु। फलस्य अपेक्षा मा करोतु, कार्यं निष्ठाय करोतु इति अर्जुनम् उपदिशति। गीता धर्मस्य शिक्षां ददाति। गीतायां कर्मयोग, भक्तियोग, ज्ञानयोगस्य च विषये सूक्ष्मविचारान् सम्यक् चर्चितमस्ति। गीतायाम् अतः गीता जीवनमार्गं दर्शयति। भगवद्गीतायाः शिक्षा तु निश्चयेन सर्वदा सर्वेभ्यः सामान्यजनेभ्यः उपयोगी अस्ति। सर्वेषां स्वस्तिर्भवतु। धन्यवादः। इदानीं बालकः पाणिनि इति कथा जयरामेन। जयराम तत्र अस्ति वा? मम नाम जयराम। अहं बालकेन्द्रस्य चतुर्थस्तरे अध्ययनं करोमि। अद्य अहम् एकां कथां वदामि। कथायाः नाम बालकः पाणिनि। पूर्वम् एकस्मिन् गुरुकुले एकः बालकः आसीत्। पाणि एतस्य बालकस्य पिता। तस्य पुत्रः पाणिनि इति। सः बालकः पाणिनि अन्यविद्यार्थिना सह गुरुकुले पाठार्थम् उपविशत् स्म, शृणोति स्म च। गुरुणा वारं वारं पाठिनं, परन्तु सः किमपि न अवगच्छति स्म, न जानाति स्म। खिन्नः बालकः मम बुद्धिः नास्ति इति गुरोः पुरतः रुदति स्म। खिन्नः बालकः शिवस्य भक्तः। गुरुणा प्रेरितः सः शिवं प्रार्थयति, तपं करोति च। बालकस्य तपसा प्रसन्नः शिवः तस्य पुरतः आगच्छति। वत्स, प्रसन्नो अस्मि। त्वं किम् इच्छसि वद, वरं ददामि इति वदति। बालकः पाणिनिः तु तपसि मग्नः। तदा महेश्वरः 14 वारं डमरुनादं करोति। तपसा उत्थितः बालकः बुद्धिमान् भवति। डमरुनादात् 14 महेश्वरसूत्राणि रचिताः पाणिनिना। एवं संस्कृतभाषायाः अक्षराणि संस्कृतव्याकरणं च उत्पन्नम् इति तु रोचकम् अस्ति खलु। धन्यवादः। धन्यवादः जयराम, सम्यक्। इदानीं कैरन् नारायणसूक्तं वदति। कैरन् तत्र अस्ति वा भवान्? अहं सम्यक् अस्मि। वदतु। हरि ओम्। मम नाम कैरन्। अहं श्रीमन्नारायणस्य भक्तः अस्मि। अहं प्रतिदिनं श्रीमन्नारायणसूक्तं पाठामि। अद्य अहं नारायणसूक्तं पाठामि।
सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं प्रभुं विश्वतः परमा नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्त विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरघं शाश्वरघं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परं ब्रह्म तत्त्वं नारायण परः नारायण परो ज्योतिरात्मा नारायण परः यच्च किञ्चित् जगत् यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्य तथा अनन्तमव्ययं कविहुं समुद्रेन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधोनिष्ठावितस्यान्तनाभ्यामुपरि तिष्ठति हृदयं तद्विजानीय विश्वस्यायतनं महत् सन्तदुःखं शिलाभिस्तु नम्बत्याकोशसन्निभं तस्यान्ते शिशिर्घुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाटिर्विशतो मुखः शोग्रभुग्विभुजन् तिष्ठन्नाहारमकरकविः मन्दे मनुष्कानीयोर्दयस्ततः नीलतो यतमध्यस्थ विद्युल्लेखे भास्वर नीवारशुखवत्तनीपीता भास्या तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः सब्रह्म तेन सोक्ष परमस्वराट हृदघुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् उत्तमं धन्यवादः कैरन् इदानीं नयाङ्का कथां कथयति शबर्याः सेवा इति कथा नमस्कारः मम नाम नयङ्का अहं मेल्बर्न् नगरे वसामि अहं बालकेन्द्रस्य 4th कक्षायाम् अस्मि अहं शबर्याः कथा कथयामि शबर्याः सेवा शबरी भिल्लकुलिया सा वने निवसति मुनीनां सेवां करोति सा प्रतिदिनं प्रातः मुनीनां सेवां करोति सा प्रतिदिनं प्रातः शीघ्रम् उत्तिष्ठति काष्ठानां सङ्ग्रहं करोति कुटीराणां पुरतः स्थापयति सूर्योदयात् पूर्वं मार्गान् सम्मार्जयति शिलाखण्डान् अपनयति च एतादृशीं सेवां का करोति इति कोऽपि न जानाति सर्वे आश्चर्यम् अनुभवन्ति एकदा मतङ्गमहर्षिः रहसि स्थित्वा तस्याः सेवां पश्यति सन्तुष्टः भवति तस्याः समीपं गच्छति आशीर्वादं करोति तस्याः भाषय पर्णकुटीं व्यवस्थापयति तां सीताराममन्त्रम् उपदिशति कालः गच्छति शबरी वृद्धा भवति श्रीरामः तत् अरण्यम् आगच्छति शबरी भदरफलानि अर्पयति रामः तानि खादति सन्तुष्टः भवति चिरञ्जीव इति आशीर्वादं करोति धन्यवादः धन्यवादः नयङ्का उत्तमम् इदानीम् अग्रिम कार्यक्रमः अस्ति शरीरस्य अवयवाः ओम तत्र अस्ति वा भवान् ओम अहं सम्यक् अस्मि
मम नाम ओमः। अहं बालकेन्द्रस्य चतुर्थकक्षायां पठामि। अद्य अहम् अवयवः वदामि। एतत् मम शरीरं। मम शरीरे अनेकानि अङ्गानि सन्ति। तानि सर्वाणि बहु उपयोगिनी भवन्ति। एतौ पादौ, तौ चलतः धावतः च। एतौ हस्तौ, एतौ कार्यकं करोतः। एतौ कर्णौ, एतौ शृणुतः। एतौ स्कन्धौ, एतौ भारं वहतः। एषा नासिका, एषा जिघ्रतः। एषा जिह्वा, एषा आस्वादयति। एते दन्ते, एते चबन्ति हसन्ति च। एताः अङ्गुल्याः, एताः गणन्ति। एते नखाः, एते खण्वन्ति। एतत् मस्तकम्, एतत् चिन्तयति। एतत् मुखम्, एतत् वदति। एषः कण्ठः, एषः गायति। धन्यवादः। श्रेया अग्रिम कार्यक्रम श्रेयया एकः शृगालः कथा। एषा कथा तु गीतायाम् अस्ति। सुपदा पाठ्यपुस्तकतः अस्ति। श्रेया। नमो नमः। मम नाम श्रेया। अहं बालकेन्द्रस्य चतुर्थकक्षायां पठामि। अद्य अहम् एककवितां वदामि। एकः शृगालः वनं गच्छति। पिपासया बुभुक्षया वनं गच्छति। सः वनं गच्छति, तत्र गच्छति, किमपि न लभते। इतोपि गच्छति, किमपि न लभते। शान्तः जायते, खिन्नः जायते। सः शान्तः जायते, खिन्नः जायते। किं च करोति सः, किं च करोति। वामतः पश्यति, दक्षिणतः पश्यति, अग्रतः पश्यति, पृष्ठतः पश्यति। स्वेदः जायते, तृषा जायते। तस्य स्वेदः जायते, तृषा जायते। किं च करोति सः, किं च करोति। पश्यति द्राक्षाफलं, सः पश्यति द्राक्षाफलम्। उपरि उपरि लतासु दृश्यते च तत्फलम्। अनुक्षणं तन्मुखे रसः जायते। किं च करोति सः, किं च करोति। एकवारम् उत्पतति, द्विवारम् उत्पतति, त्रिवारम् उत्पतति, पुनः पुनः उत्पतति। स्वेदः जायते, तस्य श्रमः जायते। किं च करोति सः, किं च करोति। आम्लं द्राक्षाफलम्, आम्लं द्राक्षाफलम्। इत्येवं कथयति सः पलायते, इत्येवं कथयति सः पलायते। धन्यवादः। धन्यवादः श्रेया, उत्तमम्। इदानीं विदुलया एका कथा। कथायाः नाम शबर्याः सेवा। पुनः पश्यामः। श्रेया, विदुला अस्ति वा तत्र? नमस्ते, मम नाम विदुला। अहं भारतदेशे तञ्जावूर् नगरतः आगच्छामि। अहं पर्त् नगरे वसामि। अहं संस्कृत भारत्यां चतुर्थकक्षायां पठामि। अद्य अस्मिन् शुभे संस्कृतदिने अहं
श्रीमद् वाल्मीकि रामायणतः शबरी नामकस्य महाभक्तस्य कथा कथयिष्यामि। शबरी बिल्लकुलिया, सा वने निवसति, मुनीनां सेवां करोति। सा प्रतिदिनं प्रातः शीघ्रम् उत्तिष्ठति, काष्ठानां संग्रहं करोति, कुटीराणां पुरतः स्थापयति। सूर्योदयात् मार्गान् सम्मार्जयति, शिलाखण्डम् अपनयति च। एतादृशीं सेवां का करोति इति कोऽपि न जानाति। सर्वे आश्चर्यम् अनुभवन्ति। एकदा मतंग महर्षि रहसि स्थित्वा तस्याः सेवां पश्यति, सन्तुष्टः भवति, तस्याः समीपं गच्छति, आशीर्वादं करोति, तस्याः वासाय पर्णकुटीं व्यवस्थापयति, तां सीताराममन्त्रम् उपदिशति। कालः गच्छति, शबरी वृद्धा भवति, श्रीरामः तत् अरण्यम् आगच्छति। शबरी बदरफलीनि अर्पयति, रामः तानि खादति, सन्तुष्टः भवति, चिरञ्जीवी इति आशीर्वादं करोति। नमस्ते, धन्यवादः। धन्यवादः विदुला, सम्यक् आसीत्। इदानीं प्रभातकालः इति एकं गीतं गायति श्रेय। नमो नमः सर्वे, मम नाम श्रेयः। अहं प्रभातकाले गीतं गायामि। उदेति सूर्यः, किरणाः स्फुरन्ति, तमो विनश्यदखिलं च कास्ति। प्रभाते वायुर्हितमातनोति, प्रभाते वायुर्हितमातनोति, लसन्ति पुष्पाणि विभाति शोभा, लसन्ति पुष्पाणि विभाति शोभा। खगादयन्ते पशवश्चरन्ति, खगादयन्ते पशवश्चरन्ति, दुहन्ति गावो ललना नमन्ति, दुहन्ति गावो ललना नमन्ति। जना स्वकार्ये निरता भवन्ति, जना स्वकार्ये निरता भवन्ति, बाला प्ररुष्यन्ति शुभं वदन्ति, बाला प्ररुष्यन्ति शुभं वदन्ति, बाला प्ररुष्यन्ति शुभं वदन्ति। वर्षन्ति मेघा धरणौ जलौघं, वर्षन्ति मेघा धरणौ जलौघं, वहन्ति नद्यः कृषकाः कृषन्ति, वहन्ति नद्यः कृषकाः कृषन्ति, रोहन्ति सस्यानि फलन्ति वृक्षा, वृष्यन्ति लोकाः सुखिनो भवन्ति, वृष्यन्ति लोकाः सुखिनो भवन्ति, वृष्यन्ति लोकाः सुखिनो भवन्ति। धन्यवादः। श्रेय। अग्रिम कार्यक्रमः अस्ति रघुवीरगद्यं वल्लभेन।
नमस्कारं मम नाम श्रीवल्लभ अद्य अहं स्वामी वेदान्तदेशिकस्कृतं रघुवीरगद्यं पाठयिष्यामि इयं गद्यं रामायणस्य सगणरूपः बालकाण्डं श्रीमान् वेङ्कटनाथार्य कवितार्क्यकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि जयत्याश्रितसन्त्रासध्वान्तविद्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः जय जय महावीरा महावीर धौरेया देवासुर समर समय समुदित निखिल निर्जर निर्धारिक निरवधिक माहात्म्य दशवदनदमित दैवत परिषद अभ्यर्थित दाशरथि भावा दिनकर कुल कमल दिवाकरा दिविचदधिपति रण सहचरण चतुर दशरथ चरम कृण विमोचना कौसल सुता कुमार भाव कंचुकित कारणाकारा कौमारकेलि गोपायित कौशिकाद्वरा रणाद्वर दुर्य भव्य दिव्यास्त्र बृंदवंतिता प्रणत जन विमत विमत न दुर्ललित धोर्ललिता तनुतर विशिक विताडन विकटित विशरारु शरारुताटका ताटकेया जटकिरण शकलधर जटिल नटपति मकुट तट नटन पटु विबुध सती दधि अधिबगुल मधुगलन ललित पद नलित रचन उपमृद निज वृजिन जगतुपल तन रुचिर परम मुनिवर युवती नुता कुशिक सुत कथित विदित नभ विविध कथा मैथिली नगर सुलोचनालोचन चकोर चंद्र खंड परशुखोदंड प्रकांडन कंडन शौंड भुजदंडा चंड कर किरण मंडल बोधित पुंडरीक बल रुचि लुंटा कलोचना मोचित जनक हृदय शंकादंका परिहृद निखिल नरपति वरण जनक द्रुहितु कुच तट विहरण समुचित करतला शतकोटि शतकुन कठिन परशुधर मुनिवर कर दूरबल मतम निज धनुराकर्षण प्रकाशित पारमेष्ट्या कृतुहर शिखरि कौतुक बृहत्युन्मुख जगदरुन्तुत चितहरि दन्ति दन्तुरो दन्त दशवदन दमन कुशल दश शतभुज नृपति कुल रुधिर चरभरित पृथुतर तटाक तद्भित पृथृक भृगुपति सुगति विकति नट परिडिषु परिका कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः धन्यवादः अति सुन्दरं धन्यवादः वल्लभ इदानीम् एकं सुन्दरं गीतं महत्या महती गीतं गायतु नमो नमः मम नाम महती अहं बालकेन्द्रस्य चतुर्थरस्य अस्मि इदानीं भारतभूषा गीतं गायिष्यामि भारतभूषा संस्कृतभाषा विलसतु हृदये हृदये संस्कृतिरक्षा राष्ट्रसमृद्धि भवतु हि भारतदेशे भारतभूषा संस्कृतभाषा विलसतु हृदये हृदये संस्कृतिरक्षा राष्ट्रसमृद्धि भवतु हि भारतदेशे विलसतु हृदये हृदये भवतु हि भारतदेशे श्रद्धा महती निष्ठा सदृढा स्नानः कार्यरतानां स्वच्छावृत्तिर्नवोत्साहो यत्नो विना विरामम् न हि विचित्तिश्चित्तविकारा पदं निदधातु सततम् तत्यपि कष्टे विपदि कदापि वयं नयामो विरतिम् विलसतु हृदये हृदये भवतु हि भारतदेशे नाहं याचे हारं मानं न चापि गौरववृद्धिं नो सत्कारं वित्तं पदवीं भौतिकलाभं कं चेत् यस्मिन् दिवसे संस्कृतभाषा विलसे जगति समग्रे भव्यं तन्महदद्भुतदृश्यं काङ्क्षे वीक्षितमाशु विलसतु हृदये हृदये भवतु हि भारतदेशे
भारतभूषा संस्कृतभाषा विलसतु हृदये हृदये संस्कृतिरक्षा राष्ट्रसमृद्धि भवतु हि भारतदेशे विलसतु हृदये हृदये भवतु हि भारतदेशे भवतु हि भारतदेशे भवतु हि भारतदेशे। धन्यवादः। अति सुंदरम, धन्यवादः महती। एतस्य गीतस्य अर्थमपि बहु सुंदरम् अस्ति। इदानीं श्री अय्यर महोदयम् आह्वयामि। बालकेन्द्रस्य कार्यक्रमः तु समाप्तम् अभवत्।